यान्ती लोहितिमानमभ्रतटिनी धातुच्छटाकर्दमैः भान्ति बालकभस्तिमालिकिरणैः मेघावळी शारदी बिम्बोष्ठद्युतिपुञ्जचुम्बनकला शोणायमानेन ते कामाक्षी स्मितरोचिषा समदशामारोढुमाकाङ्क्षते। श्रीकामाक्षि मुखेन्दुभूषणमितं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरः गच्छेद् यथा तिग्मतां शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनन्ति अमलता तल्लक्षणं लक्ष्यते। अस्माकं न धुनोति तापमधिकं धुनोति नाभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो वयमिदं केनेति नो विद्महे। नम्रस्य प्रणयप्ररूढकलहच्छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते बन्धूकप्रसवश्रियं जितवतः बंहीयसीं तादृशीं बिम्बोष्ठस्य रुचिं निरस्य हसितज्योत्स्नावयस्यायते। मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी कामाक्षी स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते। श्रीकामाक्षि तव स्मितद्युतिझरी।